जय श्री परमात्मने नमः। अथ द्वितीयो अध्यायः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यमुवाच मधुसूदन। श्री भगवान उवाच कुतस्त्वा कस्मलमिदं विस्मयसमुपस्थितम् अनार्यजुष्टं स्वर्गं कीर्तिकरमर्जुन। क्लेब्यं मा समागमः पार्थनित्यत्युपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तवोत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्मय्यं शाङ्खे द्रोणमच मधुसूदन ईशुभिः प्रतियुतश्यामि पूजार्हार्वरिसूदन। गुरून् हत्वा निमहानुभावान् श्रेयों भोक्तुं भोक्ष्यं पीयलोके हत्वार्थकामास्तु गुरून्निहेव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चेतदिग्नकर्तृन्यो गरीयो यज्ञं जयेम यदि वा नो जयेयुः। यानेव हत्वा न जिजीविषामा स्तेव स्थिता प्रमुखे धार्तराष्ट्रा कापारणदोषोपहतः स्वभावा पृच्छामि त्वां धर्मसम्मूढचेता। यच्चेयशानिश्चितं ब्रूहि तन्मे शिष्यस्तेयं साधिमां त्वां प्रपन्नं न हि प्रपश्यामि ममापनुद्याद् यच्चोकमुच्चूषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्नमद्यं राज्यं सुराणामपि चाधिपत्यम्। एवमुक्त्वा संजय उवाच एवं मुक्त्वा हृषीकेशं हे गूढाकेशः परन्तप न योतस्यैति गोविन्द मुक्त्वा तूष्णीं बभूव। तमुवाच हृषीकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्री भगवान उवाच अशोच्यान्यशोचस्त्वं प्रगावादश्च भाषसे गतासो न गतासु नानुशोचन्ति पंडिता न त्वेवाह्यं जातु नासं न त्वं नेमि जनाधिपा न चैव न भविष्यामः सर्वे व्यमता परम्। देहिनोऽस्मिन्यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीर्यस्तत्र न मुह्यते। मातृस्पृष्टास्तु कौन्तेय शीतोष्णसुखदुःखदा आगमापायिनो नित्या सा स्थितिक्षस्व भारता। यम हि न व्यथयन्ते ते पुरुषं पुरुषार्षवा समदुःखसुखं धीरं सोऽयं व्रतवाय कल्पते। नास्तो विद्यते भावो न भावो विद्यते सता उभयोरपि द्रष्टुयन् यो तस्य तत्त्वदर्शिनिभिः। न सतो विद्यते भावो न भावो विद्यते सता उभयोरपि द्रष्टुयन्ते यो तत्त्वदर्शिभिः। अविनाशी तु तद्विद्वि येन सर्वमिदं ततं विनाशमवश्यस्यास्य न कश्चित् कर्तुमर्हति। अन्तेवन्ताय मे देहा नित्यस्योक्ता शरीरिणा अनाशिनो प्रमेयस्य तस्मायुध्यस्व भारता। य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचिन्नायं भूत्वा भवितवा न भूयाम्। अजो नित्या शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदा विनाशिनं नित्यं य एनमज्जव्यं कथं स पुरुषा पार्थ कं धात्यति हन्तिकम्। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि नन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावका
न चेदं क्लेदयन्तापो येन शोषयति वारुता अच्छेदोऽयं दायोऽयं क्लेदो यशोष्यं च नित्यं सर्वगतास्थाणुर्चलोऽयं सनातनम् एवक्तोऽयं चिन्तोऽयं विकार्योऽयं मुच्यते तस्मादेवं विदित्वेनं नानुशोचति महर्षि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि जातस्य हि ध्रुवं मृत्युर्ध्रुवं जन्ममृतश्च स तस्माद् परिहार्येऽर्थे नैतं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत व्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेन्माश्चर्यवत् तथैव चान्यम् आश्चर्यवच्चेन्यमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चिदहम् देहि नित्यं बदोऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि नैतं शोचितुमर्हसि स्वधर्ममचावेक्ष्य न विकम्पितुमर्हसि धर्माब्धियुद्धच्छेयोऽयन् अक्षतृतीयस्य न विद्यते यदच्चयाश्चोपपन्नं स्वर्गद्वारं पाव्रतं सुखिना क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अकीर्ति चापि भूतानि कथयिष्यन्ति देवस्यां सम्भावितस्य च कीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतं मश्यन्ते त्वां महारथा येषां च त्वं बहुमतो भूत्वा यस्यसि बलागमम् अवाच्यवादश्च बहुन् दिश्यन्ति त्वाहिता निन्दस्तिस्तव सामर्थ्यं ततो दुःखतरं नु किम् हतो वा प्रापस्यसि स्वर्गा जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयम् सुखदुःखे समे कृत्वा लाभालाभो जयाजयो युद्धो ततो युद्धाय युज्यस्व नैवं पापं वा पश्यसि एषा ते विहिता शाङ्के बुद्धिर्योगे त्विमां शृणु बुद्धया युक्तयो यया पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमपश्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धि वैकेय्य कुरु नन्दन बहुशाखावन्तश्च बुद्धयो व्यवसायिनां यामिमां पुष्पितां वाचं प्रवदन्त विपश्चिता वेदवादरता पार्थ नान्यदस्तीति वादिनः कामात्मान् स्वर्गपरा जन्मकरं फलप्रदां क्रियाविशेषबहुलां भोगेश्वर्यगतिं प्रति भोगेश्वर्यप्रसक्तानां तया प्रहतचेतसां व्यवसायात्मिका बुद्धि समाधो न विधीयते त्रैगुण्यविषया वेदा निस्त्रैर्गुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो नियोगक्षेम आत्मवान् यावानर्थ उदपाने सर्वथा सम्पल्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणश्च विजानताम् कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गो यस्तकर्मणि योगस्था कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जया सिद्धसिद्ध्यौ समो भूत्वा समत्वयोग उच्यते दूरेण वरं कर्म बुद्धियोगा धनञ्जया बुद्धो शरणं विच्छा कर्पणा फलहेतवा बुद्धियुक्तो जहाति ये उभय सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योगा कर्मसु कुशलम् कर्मजं बुद्धियुक्ता हि
फलं त्यक्त्वा मनीषिणा जन्मबन्धविनिर्मुक्ता पदं गच्छन्ति नामयम्। यदा ते मोहकलिलं बुद्धिर्व्यतिरिच्यते तदा गन्तासि निर्वेदं श्रोतश्च च। श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धि तदा योगं वापस्यसि। स्थितप्रज्ञस्य का भाषा समाधिस्थिस्य केशवा स्थितिधिः भाषेण किमासीत् व्रजेत किम्। श्रीभगवानुवाच प्रजहासि यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टा स्थितप्रज्ञश्च दुष्यते। दुःखेष्वनुद्विग्नमनः सुखेषु विगतस्पृहा वीतिरागभयक्रोधा स्थितधीर्मुनिरुच्यते। या सर्वत्रान्विष्णेस्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संघर्ते चायं कुर्म्यङ्गानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषयानि निवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परमं दृष्ट्वा निवर्तते। यतत व्यापी कौन्तेय पुरुषस्य विपश्चिता इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य युक्त आसीत् मत्परा वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसा संगस्तेषुपजायते संगात् संजायते कामः कामात् क्रोधोऽभिजायते। क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिभ्रंशात् बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तेषु विषयान् निन्द्रियैश्चरन् आत्मश्चैर्विधेयात्मा प्रसादमधिगच्छति। प्रसादे दुःख सर्वाणां हानिरस्योपजायते प्रसन्नचेतसो व्यासु बुद्धि प्रियवतिष्ठिते। नास्ति बुद्धिर्युक्तस्य चायुक्तस्य भावना न चाभाव्यता शान्ति शान्तस्य कुते सुखम्। इन्द्रियाणां हि चरतां यन्मनोऽनुविधीयते तदस्य हरति प्रज्ञां वायुर्नाव विमांभसि। तस्माद्दस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृति भूतानि या निशा पश्यतो मुनिः। आपूर्यमाणं मचलं प्रतिष्ठं समुद्रमापा प्रविशन्ति यद्वद् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नुत् नैकामकामी। विहाय कामान् सर्वान् पुमांश्चरति निःस्पृहा निर्ममो निरहङ्कारः स शान्तिमधिगच्छति। एषा ब्राह्मी स्थितिः पार्थिनेन प्राप्य विमुह्यति स्थित्वा सामन्तकालेऽपि ब्रह्मनिर्वाणमृच्छति। ॐ तत्सदिति श्रीमद्भगवद्गीतासु निशस्तु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयो अध्यायः। हरि शरणं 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 हरि शरणं। कृष्णार्पणमस्तु।